संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 12 चित्तभूमी निरोधेन शुक्लकृष्ण गती योगम। श्री गणेशाय नमः। दक्ष उवाच शुक्लां कृष्णां गतिं ब्रूहि याभ्यां मुक्तिमवाप्नुयात् संसारं च यथा योगिन् दयया सर्वतारक। मुद्गल उवाच कर्मत्वं त्रिविधं विद्धि कर्मा कर्म विकर्मगं स्वधर्मवर्जितं सर्वं कर्म विकर्म संज्ञकं स्वधर्मसंयुतं कर्म यो भोगवासनया युतं कर्म संज्ञं विजानीहि कृष्णगतिपदप्रदं ब्रह्मार्पणतया कर्म स्वधर्मस्थं भवेत् परं शुक्लगतिमयं विद्धि मुक्तिदं तदकर्मकम् आग्नेयं ज्योतिर्यानमुत्तराख्यं दिवा तथा शुक्लगतिमयं सर्वं जानीहि मुक्तिदायकं चान्द्रं ज्योतिर्धूमरात्रि दक्षिणायनमेव यत् कृष्णगतिस्वरूपं तज्जानीहि जनिमृत्युदं तयोर्भेदं प्रवक्ष्यामि लोकानां हितकाम्यया येन द्वैधं परित्यज्य ब्रह्मणि निरतो भवेत् निष्कामिकं कर्म कृत्वा मृतो नरो यदा भवेत् रात्रौ स दक्षिणार्के वा न तं गृह्णन्ति देवताः देवभोगांस्तिरस्कृत्य ब्रह्मार्पणपरायणं नरं तं किं करिष्यन्ति देवाः सर्वसुखप्रदाः अतो दाहे स वै दक्ष अग्निज्योतिः स्थगो भवेत् दिवसे समनुप्राप्ते दैवतगस्तथा उत्तरायणसम्भूते स गच्छेद् भानुमण्डले प्रलये मण्डलस्यैव नाशे पुरुषगो भवेत् महाप्रलयवेलायां प्रकृतेः पुरुषस्य च नाशे ब्रह्मणि गच्छेत् स ब्रह्मभूतो भवेत् ततः सकामकं कर्म कृत्वा दिवसे उत्तरायणे मृतं नरं न तं भानुर्गृह्णाति कामनायुतं सदागे धूमसंस्थश्च यदा रात्रिः समागता तदा तस्यां समाश्रित्य तथा तिष्ठेत् प्रजापते दक्षिणायनमानन्दागतं वीक्ष्य तत्क्षणात् विमानवरमारुह्य गच्छेत् स्वर्गं विहाय सा चान्द्रं ज्योतिः समाश्रित्य भोगान् भुङ्क्ते स्वकर्मजान् कर्मप्रमाणमार्गेण नानास्वर्गपरायणः विधिं तत्र प्रवक्ष्यामि चन्द्रकलासमुद्भवम् अमृतं देवलोकेषु स्वर्गेषु भोगदं परम् इह कर्म कृतं पूर्णं नरैस्तद्मृतात्मकं भवति चन्द्रगं सर्वं तेन कलायुतो भवेत् शुक्लपक्षे क्रमेणाय मे कलया प्रभुः वृद्धियुक्ता स्वयं पूर्णः पूर्णिमायां प्रदुष्यते कृष्णपक्षे सुरः सर्वे कर्मेणामृतभोजिनः पिबन्ति चन्द्रसंस्थं तद्मृतं तृप्तिकारकं तेन तृप्तियुताः सर्वे
भवन्ति मासमानतः अमायां पतितश्चन्द्र औषधिषु न संशयः अथ औषधयश्चेद्या नरेण नैव निश्चितम् अमायां चन्द्रसंयोगयुक्तः सुखपरायणः अन्तश्चन्द्रभवं सर्वममृतं देवि भूमिषु चान्द्रास्वर्ग इति प्रोक्तस्तेनैवं वेदवादिभिः देवानां विदिधानानं सकर्म कृत्वा सकामकं कर्माङ्गदेवमभ्यश्चर्य गच्छेत् समर्प्य तत्क्रियां तत्तलश्लोकसुखं भुक्त्वा नानाभोगसमन्वितं भोगान्ते पुनरेवासौ मेघमण्डलगो भवेत् तत्र जलमयो भूत्वा पदेद् वृष्ट्या स भूमिषु तदौषधिगो भूत्वा भवेन्मयस्ततः ततो वीर्यं समाश्रित्य गच्छेत् जठरे स्त्रियः तत्र तत्त्वानि तं दक्ष आविंशति न संशयः क्षेत्रज्ञ संस्थितस्तत्र तत्त्वयि क्षेत्रं विनिर्ममे विधिं तस्य प्रवक्ष्यामि गर्भोपनिषदि भवं तत्रैकदिवसेनैव स्त्रीवीर्ये रक्तसंश्रिते तस्मिन् सम्मिलं कृत्वा तदाकारो भवेन्नरः ततस्त्रिदिवसैर्सोऽपि फेनरूपो भवेन्नरः बुबुद्धः पञ्चदिवसैः सप्तदिनैस्तथा तच्चतुर्दशैः दिवसैः फुल्लतां गतः पञ्चविंशतिभिस्तत्र मांसरूपो भवेत् स्वयं मासेन कठिनत्वं स प्रगच्छेत् तत्र संस्थितः द्विमासाभ्यां शिरोयुक्तो भवेत् तत्र प्रजापति त्रिमासैः कण्ठसंयुक्तश्च चतुर्मासैः त्वचायुतः पञ्चमासैर्भवेज्जन्तुरिन्द्रैः संयुतः क्रमात् अवयवादिसंयुक्तो नखरोमसमन्वितः भवेन्मुखेन संयुक्तो मासैः षड्भिर्न संशयः तत इन्द्रियसम्भूतं ज्ञानं भवेत् क्रमेण वै षण्मासैः पूर्णैश्चाकृतिः पूर्णा भवेत् परा पूर्वकर्मानुसारेण यादृशी योनिरा भवेत् तादृशाकृतिसंयुक्त इन्द्रियैश्च समन्वित सप्तमासैर्भवेज्जन्तुश्चेतनया समन्वितः उदरे प्रचरेत् सोऽपि मातुर्दुःखसमन्वितः अवकाशविहीनः स पीडितो जन्तुभिः सदा मूर्च्छां गच्छेत् पुनः संज्ञां कोमलोऽतीव मानवः अष्टमासैस्तत्र बुद्धियुक्तो भवेन्नरः सांख्ययोगपरो भूत्वा ध्यायेत् ब्रह्म सनातनम् अतिसङ्कोचभावेन पीडितो जन्तुभिस्तथा मातुर्भक्ष्यान्नदोषैः स वेदना संयुतो भवेत् गर्भदुःखः स विज्ञाय तान्निवृत्त्यर्थमादरात् सांख्ययोगपरो भूत्वा भजेत्तं गणनायकं ततस्तत्र भवेत् तस्य ज्ञानं परमसौख्यदं तेनानन्तरभवानां स दृष्ट्वा
दुःख निवृत्तिगः अनन्यमनसा देवं स्तोत्रैर्महामतिः गर्भवास प्रशान्त्यर्थं ब्रह्मभूयार्थमादरात् गर्भ उवाच नमस्ते गणनाथाय ब्रह्मणे ब्रह्मरूपिणे अनाथां प्रणाथाय विघ्नेशाय नमो नमः ज्येष्ठराजाय देवाय देवदेवेशमूर्तये अनादये परेशाय चादिपूज्याय ते नमः सर्वपूज्याय सर्वेषां सर्वरूपाय ते नमः सर्वादये परब्रह्मन् सर्वेशाय नमो नमः गजाकारस्वरूपाय ते नमः सर्वपूज्याय सर्वेषां सर्वरूपाय ते नमः सर्वादये परब्रह्मन् सर्वेशाय नमो नमः गजाकारस्वरूपाय गजाकारमयाय ते गजमस्तकधाराय गजेशाय नमो नमः आदिमध्यान्तभावाय स्वानन्दपतये नमः आदिमध्यान्तहीनाय स्वादिमध्यान्तगायते सिद्धिबुद्धिप्रदात्रे च सिद्धिबुद्धिविराहिणे सिद्धिबुद्धिमयायैव ब्रह्मेशाय नमो नमः शिवाय शक्तये चैव विष्णवे भानुरूपिणे मयीनां मायया नाथ मोहदाय नमो नमः किं स्तौमि त्वां गणाधीश यत्र वेदादयोत्परे योगिनः शान्तिमापन्ना अतः स्वां प्रणमाम्यहं रक्ष मां गर्भदुःखात्वं त्वामेव शरणागतं जन्ममृत्युविहीनं वै कुरुष्व ते पदप्रियम् एवं संस्तुतवतं तं नवमासादनन्तरं प्रसूतिजो न महावायुर्बहिः कुर्यान्नरं क्षणात् वायुना चालितः सोऽपि मुमुर्छ दुःखसंयुतः संकीर्णाङ्गः पदे जन्तुर्धरण्यां योनिमार्गतः भवेत् स सावधानोऽत्र विस्मृतो ज्ञानमुत्तमं बालभावधरः कुर्यात् रोदनधरणितले फलहीनं भवेत् सर्वं गर्भागारकृतं महत् ज्ञानादिकमतो भूमौ साधयेत् सर्वमञ्जसा न साधितं नरेत्राण कर्मभूमौ प्रजापदे ज्ञानादिकं तदा सोऽपि गर्भजं दुःखमश्नुते एवं कृष्णागतिश्चैव कथिता ते विशेषतः जन्ममृत्युकरी जन्तोः सुखदुःखप्रदायिनी इदं गर्भकृतं स्तोत्रं यः पठिष्यन्ति मानवः स भुक्त्वा सकलान् भोगान्नन्ते स्वानन्दगो भवेत् न कदाचित् लभत्सोऽपि गर्भवासं प्रजापते अतिविशेषतो जन्तुर्निरन्तरमिदं जपेत् अधुना कथयिष्यामि ह्यन्यमर्थं सुखप्रदं शुक्लकृष्णगतिसंस्थं येन ज्ञानेन तयोर्भवेत् भुक्तिमुक्तिप्रलोभार्थं नरः कुर्योन्निरन्तरं कर्मधर्मसंयुक्तो नानादैवसयोगवित् उत्तरायाणे भानौ दिवसे वामृतो भवेत् स चाग्निलोकमासाद्य तपोयुक्तो भवेत् सदा तत्र भोगे सुतां ज्वाल्य गच्छेच्छक्तिं महामतिः तत्राभिमानमृत्युं
सृज्य गच्छेद्दिवं दिवाकरम् अतिध्यानेन संयुक्तस्य तत्रात्मानं सचिन्तयेत् अन्तरात्मान सृज्य गच्छेद् विकुण्ठमेव च तत्रानन्दं परित्यज्य शिवं गच्छेन्य संशयः तत्र साक्षित्वं उत्सृज्य गच्छेत् स्वानन्दमञ्जसा तत्र गणेश्वरं दृष्ट्वा ब्रह्मीभूतो नरो भवेत् शुक्लगतिप्रभावेण कथितं ते प्रजापते यदा दक्षिणगे भानौ रात्रौ वासमृतो भवेत् मुक्तिमुक्तिपरः सोऽपि गच्छेत् स्वर्गं ततो नरः नानास्वर्गफलं भुक्त्वा स्वकर्मनिर्मितं नरः पुनः पतेद्विधे भूमौ तत्र मोक्षरुचिर्भवेत् ततः शुक्लां समाश्रित्य मोक्षं गच्छेत् स योगवित् एवं जानीहि भो दक्ष गत्योर्मार्गं पुरातनं यदैकदेवतां श्रित्वा तद्भक्तस्तत्परः सदा उपासनाविधानेन स्वधर्मस्थो भजेत् सतां संहृतः स्वेष्टदेवस्य लोकं गच्छेन्न संशयः तत्क्षणाश्चन्द्रसूर्याख्यौ मार्गौ नैव प्रकीर्तितौ तत्र भोगान् प्रभुञ्जानः सपतेदिह निश्चितं त्रिगुणान्मया देवास्तेषां नाशे प्रजापते यदा गणेश्वरं सोऽपि भजेत्रैव मानवः अन्ते स्वानन्दगो भूत्वा ब्रह्मभूतो भविष्यति स्वानन्दो नाशहीनश्च तदा ब्रह्मसुखप्रदः अतः स्वानन्दमाश्रित्य ब्रह्मीभूतो भविष्यति मरणे दागहीनश्चेत्तेजस्त्वत्वं समाश्रितः अथवा धूम्रतत्त्वं स शुक्लकृष्णगतिमिश्रितः पूर्ववत् सर्वमाख्यातं तस्य सर्वं प्रजापते एवं विस्तरतो गत्यो कथितं ते प्रजापते अतो गणेश्वरं दक्ष समाश्रयाहितप्रदं योगक्षेमं स ते कुर्याद् नन्यचेतसा सदा न शुक्ला नैव कृष्णा ते भविष्यति गतिः कदा ब्रह्मभूयमयं भावं प्राप्यसे नात्र संशयः ॐ तत्सदिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरिते मुद्गलदक्षसंवादे योगामृतार्थशास्त्रे चित्तभूमिनिरोधेन शुक्लकृष्णगतियोगो नाम 12ोऽध्यायः इति योगगीतासूपनिषत्सु सुगमासु 8मोऽध्यायः।